भारतम् अद्य प्रभृति कृत्रिमबुद्धिमत्त्वविषयकस्य वैश्विकसहभागितापरस्य शिखरसम्मेलनस्य समाचरेत् अध्यक्षताम्। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां समुद्घाटयेत् सम्मेलनम् एतत्। राजस्थाने अद्य नूतनमुख्यमन्त्रिणः नामघोषणायाः अस्ति सम्भावना। जयपुरे आयोक्ष्यमाणे भाजपा विधायकदलीयोपवेशने पर्यवेक्षकत्वेन राजनाथसिंहः, विनोदतावडेः अथ सरोजपाण्डेः सम्मिलिताः भवेयुः। मध्यप्रदेश छत्तीसगढ़ राज्ययोः प्रवर्तमानमासिके 13 दिनाङ्के शपथग्रहणसमारोहः स्यात् अनुष्ठितः। मोहन यादवः मध्यप्रदेशस्य अथ विष्णुदेवसायः छत्तीसगढ़ राज्यस्य मुख्यमन्त्रित्वेन प्रतिज्ञावचनं स्वीकरिष्यतः। उत्तरप्रदेशस्य यात्रायामस्ति राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य लखनऊ-नगरे IIIT इत्येतस्य भारतीय सूचना प्रौद्योगिकी संस्थानस्य द्वितीये दीक्षान्तसमारोहे असौ समाचरेत् सहभागिताम्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः जो बाइडेन इत्यस्य अथ यूक्रेन देशस्य राष्ट्रपतेः जेलेन्स्की इत्येतस्य मध्ये अद्य व्हाइट हाउस इति भवने आचर्येत मन्त्रणा। नेतृद्वयमध्ये सैन्यसहायतां समेत्य अनेकेषु प्रकरणेषु भवेत् चर्चा। अथ क्रीडावार्तासु भारत दक्षिणाफ्रिकयोः मध्ये क्रीडात्रयसमन्वितायाः 20-20 शृङ्खलायाः द्वितीया क्रीडा अद्य GQ बेरहा प्राङ्गणे। प्रथमा क्रीडा तावत् वर्षाभे आसीत् निरस्ता। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य राजधान्यां नवदिल्ल्यां कृत्रिमबुद्धिमत्त्वविषयकस्य वैश्विकसहभागितापरस्य शिखरसम्मेलनस्य उद्घाटनं कुर्यात्। कृत्रिमबुद्धिमत्त्वविषयकः वैश्विकसहभागितापरः विषयः वस्तुतः बहुहितोदाहरणसम्बद्धा परिकल्पना अस्ति, यत्र 29 सदस्यदेशाः सन्ति। कृत्रिमबुद्धिविषयेण सह सम्बद्धानां प्राथमिकतानां विषये अत्याधुनिकशोधानां व्यावहारिकक्रियाकलापानां च सर्वेभ्यः सुलभीकरणम् एतस्मिन् विषये सिद्धान्ताभ्यासदृग्भ्याम् अन्तरपूरणम् उद्देश्यभूतमस्ति। अवधातव्यमस्ति यत् भारतम् एतस्याः शिखरसम्मेलनसमायोजनपरायाः संस्थायाः अग्रिमवर्षार्थम् अध्यक्षः अस्ति। शिखरसम्मेलनक्रमे कृत्रिमबुद्धिविषयम् आलक्ष्य वैश्विकस्वास्थ्यशिक्षा-कौशल-दत्तांशप्रबन्धनादिसम्बद्धानि कार्यशाला सत्रादीनि अनेकानि अनुष्ठितानि भवेयुः। शिखरसम्मेलनस्य अन्येषु मुख्यविषयेषु तावत् शोधसङ्गोष्ठी, कृत्रिमबुद्धिसंसारपरिवर्तकेभ्यः विशेषपुरस्कारः, भारतीयासम्बद्धा हि विशिष्टा प्रदर्शनी इत्येतत् सर्वमपि अन्तर्हितम् अस्ति। एतस्मिन् शिखरसम्मेलने देशस्य 50तः अधिकाः कृत्रिमबुद्धिमत्त्वविशेषज्ञाः, सार्धैकशतवक्तारः च भागं गृह्णीयुः। एतदतिरिच्य इंटेल, रिलायंस जियो, गूगल, मेटा, AWS, योटा, नेटवेब, पेटीएम, माइक्रोसॉफ्ट, मास्टरकार्ड, NIC, STPI, इमर्स, जियो हैप्टिक, भाषिणी इत्यादीनि संस्थानादीनि विभिन्नेषु कार्यक्रमेषु भागं गृह्णीयुः। अत्र तावत् एष विशेषः यत् कृत्रिमबुद्धिमत्तापरकस्य समग्रस्य उपक्रमस्य अन्तर्गतं विजेतारः छात्राः स्वनवोद्यमपरं सन्दर्शादिकमपि युवकृत्रिमबुद्धिमत्ताख्यस्य उपक्रमे प्रदर्शयितुं शक्नुयुः। राजस्थाने भारतीय जनता पार्टी इति दलस्य विधायकदलीयनेतुः नामनिश्चयार्थं नवनिर्वाचितानां विधायकानां मन्त्रणा अद्य जयपुरे समाचर्येत। दलस्य सर्वे नवनिर्वाचिताः विधायकाः उपवेशने नूनं भवेयुः सम्मिलिताः इति निर्देशः तावत् प्रकाशितः अस्ति। दलस्य प्रदेशमहासचिवः विधायकः च भजनलालः सूचितवान् यत् नवनिर्वाचितानां विधायकानां पञ्जीकरणं मध्याह्ने समारभेत। दलाध्यक्षेण JP नड्डा इत्येतेन नियुक्ताः पर्यवेक्षकभूताः केन्द्रीयमन्त्री राजनाथसिंहः, विनोदतावडेः अथ सरोजपाण्डेः अपि अत्र उपवेशने उपस्थिताः भवेयुः। भारतीय जनता पार्टी इति दलस्य वरिष्ठः नेता डॉ मोहन यादवः श्वः भोपाले मध्यप्रदेशस्य मुख्यमन्त्रित्वेन शपथं गृहीता। गतदिने आचरिते भाजपा विधायकदलोपवेशने डॉ मोहन यादवः सर्वसम्मत्या विधायकदलस्य शीर्षनेतृत्वेन चितः जातः आसीत्।
उपवेशने भारतीय जनता पार्टी दलस्य वरिष्ठः नेता शिवराज सिंह चौहानः विधायकदलस्य नवनेतृत्वेन मोहन यादवस्य नाम प्रस्तावितवान्। तावत् मध्यप्रदेशस्य राज्यपालेन मंगूभाई पटेलेन भारतीय जनता पार्टी इत्येतस्य विधायकदलनेता मोहन यादवः राज्ये प्रशासनरचनार्थम् आमन्त्रितः आसीत्। राष्ट्रपतिपदासीनायाः द्रौपदी मुर्मुवर्यायाः उत्तरप्रदेशयात्रायाः अद्य द्वितीयम् अन्तिमं च दिनम् अस्ति। अद्य राष्ट्रपतिः लखनौनगरे भारतीयसञ्चारप्रौद्योगिकी संस्थानस्य द्वितीयदीक्षान्तसमारोहे मुख्यातिथित्वेन सम्मिलिता भवेत्। गतदिने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः लखनौनगरे डिवाइन हार्ट फाउण्डेशन इत्येतस्य 27 स्थापनादिवससमारोहे सहभागितां समाचर्य उक्तवती यत् चिकित्साधिकं स्वास्थ्यं प्रति जागरूकता आवश्यकी इति। तावत् गतदिने एव राष्ट्रपतिवर्या वाराणसी स्थितस्य महात्मागान्धिकाशीविद्यापीठस्य 45तमे दीक्षान्तसमारोहे सम्मिलिता अभवत्। अत्रान्तरे तया उक्तं यत् काशीविद्यापीठेन स्वतन्त्रतायाः साम्प्रतं यावत् देशस्य प्रगत्यै महत्त्वपूर्णा भूमिका निर्व्यूढा इति। काशीनगर्याः महत्त्वं प्रतिपादयन्ती राष्ट्रपतिवर्या उक्तवती यत् काशी न केवलम् ऐतिहासिकी नगरी प्रत्युत प्रतिक्षेत्रं जगतः मार्गं प्रशस्तं कुर्वती एषा नगरी इति। ब्रिटिश शासन की सहायता और नियंत्रण से दूर रहते हुए भारतीयों द्वारा पूर्णतः भारतीय संसाधनों से निर्मित काशी विद्यापीठ का नामकरण महात्मा गांधी काशी विद्यापीठ करने के पीछे हमारे स्वाधीनता संग्राम के आदर्शों के प्रति सम्मान व्यक्त करने की भावना निहित है। उन आदर्शों पर चलना तथा अमृतकाल के दौरान देश की प्रगति में प्रभावी योगदान देना यहाँ के विद्यालयों द्वारा विद्यापीठ के राष्ट्र निर्माता संस्थापकों के प्रति सच्ची श्रद्धांजलि होगी। प्रधानमंत्री नरेंद्र मोदी ह्यः दृश्य श्रव्य माध्यमेन विकसित भारत इत्येतस्याः युवध्वनि योजनार्थम् एकां कार्यशालां सम्बोधितवान्। नीति आयोगेन आयोजित कार्यक्रमे देशस्य विभिन्न विश्वविद्यालयाः राज्यपालाः युवकाः च उपस्थिताः अभवन्। सः उक्तवान् यत् युवानः देशं विकसितं कर्तुम् आगामि 25 वर्षात्मकसमयस्य प्रतिफलं प्रयुञ्जीरन् एकं प्रणम् एका चेतना च इत्येतेन सह नवोर्जया विस्तृतं ते चिन्तयेयुः अग्रे ते सर्वे वर्धेरन् स्वयं चैतदर्थं प्रारंभं कुर्युः इति। माय गॉव के अंदर विकसित भारत @2047 सेक्शन लॉन्च हुआ है। इसमें विकसित भारत के विजन के लिए आइडियाज का एक सेक्शन है और क्योंकि आइडिया की शुरुआत ही आई से होती है, इसलिए इसमें ऐसे आइडिया चाहिए जिसमें वर्णन हो कि मैं स्वयं भी क्या कर सकता हूं। और आइडिया में जैसे आई सबसे पहले है, इंडिया में भी आई सबसे पहले है। यानी अगर हमें सफलता पानी है, लक्ष्यों की प्राप्ति करनी है, उचित परिणाम लाना है, तो स्वयं के आय से ही शुरू होता है। उच्चतम न्यायालयः जम्मू कश्मीरतः 77-300 निरस्तीकरण प्रक्रियां तदुद्देश्यं च उचितम् अघोषयत्। केन्द्रप्रशासनस्य एतत् सम्बद्धयाचिकासु निर्णयं श्रावयन् उच्चतम न्यायालयः 19-2000 ऑगस्ट मासस्य 5 दिनाङ्कस्य निर्णयं यथावत् स्थापयितुम् आदिष्टवान्, यतः एष निर्णयः संविधानसीमागतः इति। उच्चतम न्यायालयेन कथितं यत् जम्मूकश्मीरक्षेत्रं भारतस्य अभिन्नम् अङ्गमस्ति। भारते विलयेन सहैव एतेन स्वसम्प्रभुता लोपिता आसीत्। यद्धि भारतीय संविधानस्य अनुच्छेदेन 77-300 अनुच्छेदेन हि स्पष्टम्। अतः राष्ट्रपतिनिर्णये प्रश्नाय न कथमपि अस्ति अत्र अवसरलेशः। उच्चतमन्यायालयानुसारेण देशस्य संविधानस्य पूर्णतः जम्मूकश्मीरे प्रवर्तनाय जम्मूकश्मीरराज्यस्य अनुमतेः सर्वथा आवश्यकता नास्ति। उच्चतमन्यायालयेन केन्द्रशासितप्रदेशत्वेन लद्दाखस्य पुनर्गठनं यथावत् स्थापितं। जम्मूकश्मीराय अचिरेण राज्यपदं प्रदातुं निर्देशाः
च ख्यापिताः। सहैव निर्वाचनायोगः 24-द्विसहस्रतमाब्दस्य सेप्टेम्बर् मासस्य 30 दिनाङ्कं यावत् जम्मूकश्मीर विधानसभा निर्वाचनं विधातुम् उच्चतमन्यायालयः निर्दिष्टवान्। जम्मूकश्मीरतः 77-300-अनुच्छेदनिरसने केन्द्रस्य निर्णये उच्चतमन्यायालयस्य घोषणामालक्ष्य प्रधानमन्त्री नरेन्द्रमोदी प्रशंसावचनम् अभिव्यक्तवान्। सः एक्स इत्याख्ये सामाजिकान्तर्जालपटले ह्यः लिखितवान् यत् 77-300तमस्य अनुच्छेदस्य निरस्तीकरणसन्दर्भे अद्यतनः उच्चतमन्यायालयस्य निर्णयः ऐतिहासिकः। उच्चतमन्यायालयेन 19-द्विसहस्रतमाब्दस्य ऑगस्ट मासिकः 5 दिनाङ्कः भारतसंसदा गृहीतनिर्णयस्य संवैधानिकरूपेण साधुत्वं प्रतिपादितम्। अयं जम्मूकश्मीरलद्दाखानाम् अस्माकं भ्रातृभ्यः भगिनीभ्यः च आशा प्रगत्यैकतानां भव्या घोषणा अस्ति। अहं जम्मूकश्मीरलद्दाखस्थान् जनान् आश्वस्तान् कर्तुमिच्छामि यत् भवतां स्वप्नपूर्त्यर्थम् अस्माकं प्रतिबद्धता अखण्डिता अस्ति। प्रगतिलाभः अस्माकं समाजस्य सर्वाधिकशिथिलतलस्थितवर्गान् यावत् प्राप्तः स्यात् ये 77-300-अनुच्छेदपीडिताः आसन्। अद्यतननिर्णयः विधिसम्मतः एव निर्णयः नास्ति, प्रत्युत आशाकिरणस्वरूपमपि। उज्ज्वलभविष्यवचनबद्धता सुदृढसङ्घटितभारतनिर्माणस्य च अस्माकं सामूहिकसङ्कल्पप्रमाणमात्रम् अस्ति। जम्मूकश्मीरात् 77-300-अनुच्छेदस्य निरसनविषये केन्द्रनिर्णये उच्चतमन्यायालयस्य प्रत्यग्रनिर्णयम् आलक्ष्य गृहमन्त्री अमितशाह अपि स्वहर्षं प्रकटितवान्। सः एक्स इत्याख्ये पटले लिखितवान्, अहं 77-300-अनुच्छेदसमाप्तिनिर्णयं यथावत् स्थापयितुं भारतस्य सम्मान्योच्चतमन्यायालयस्य निर्णयस्य स्वागतं करोमि। 19-द्विसहस्रतमाब्दे ऑगस्ट मासिके 5 दिनाङ्के प्रधानमन्त्री नरेन्द्र मोदी 77-300-अनुच्छेदस्य निरसनाय दूरदर्शिनिर्णयं कृतवान्। तदा प्रभृति जम्मूकश्मीरे शान्तिः सामान्यस्थितिः च प्रत्यावर्तिता। कदाचित् हिंसा संघर्षरतखाते उन्नतिविकासाभ्यां मानवजीवनाय एतद्द्वारा नवीनः अर्थः प्रदत्तः अस्ति। पर्यटन कृषिक्षेत्रेषु समृद्ध्या जम्मूकश्मीर-लद्दाख वास्तव्यानां धनागमः वर्धितः। उच्चतमन्यायालयस्य निर्णयेन सिद्धं यत् 77-300-तमानुच्छेदसमाप्तिनिर्णयः पूर्णतः संवैधानिकः आसीत् इति। भारत-दक्षिणाफ्रीकयोः मध्ये क्रीडात्रयसमन्वितायाः 20-20 शृङ्खलायाः द्वितीया क्रीडा अद्य जिक्यूबेरः प्राङ्गणे क्रीडिष्यते। रविवासरे अनयोः प्रथमा क्रीडा वर्षाभिः निरस्ता आसीत्। भारतेन तावत् शृङ्खलायां स्वानुभवी क्रीडकान् विश्रामाय युवकेभ्यः च क्रीडनाय अवसरः प्रदत्तः अस्ति। आगामिवर्षे भाव्यमान 20-20 विश्वचषकप्रतियोगितां सन्ध्याय युवकेभ्यः एषः अवसरः दीयमानः अस्ति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।